मृवारूपमिव बन्धनान्मृत्योर्मुक्षीयममृतात् हरि ओं मरीचं वाचं प्रपद्यये मनोजजुः प्रपद्यये श्यामप्राणं प्रपद्यये चक्षुश्रोतं प्रपद्यये वागोजः सहोजोमयि प्राणापानो जज्मे चेन्द्रं चक्षुहृदयस्य मनसो वा तेत्रणं बृहस्पतिर्मेतद्यथांसु सन्नो भवतु भुवनस्पतिः भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानचित्र आभुवधूति सदा मृदशकाः कयायस्यामृताः हस्त्वा सद्यो मदानां मघोष्टो मदसदन्नः दृणाचिदारुजेषुः अभिपुनः सखीनाम्बिता जरितॄणां शतं भवायशो योतिः कया तन्न उत्वयाभिप्रा मन्दसे प्रखरः कया स्तोत्रव्यय आभरः इन्द्रो विष्णुस्य राजते सन्नो अस्तु द्विपदे चतुष्पदे सन्नो मित्राः वरुणः सन्नो भवद्वर्जमां सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागो सन्नस्त्वया दुसूर्यः सन्नः कनिक्रदन्नवः पर्जन्ययो अभिवर्खतु अहिनिशां भवन्नो नः शघुरात्रि प्रतिधीयतां सन्न इन्द्र अग्नि भवताः तमनो सन्न इन्द्रवरुणारातव्यय सन्न इन्द्रपुखाणावव्यज सातोषमिन्द्रसोमासो विताय संजयो सन्नो देवीरवस्तय आपो भवन्तु पीतये सन्योरविस्रवन्तु नः शयो नावृदवी नो भवानृशरानिवेशनी जच्छानः शर्मशप्रथाः आपो हि सोमयो भुवस्तान ऊर्जे दधातनः महेरण्याय चक्षसे यो वः शिवतमो रजस्यस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामोजय्यजा न्याययजिन्वतः आपो जञ्जथा च नः ध्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेदिः ॐ धृते द्रङ्घोषमामित्रयमा चक्षुषा सर्वाणि भूतानि समीक्ष्यन्तां मित्रस्य चक्षुषा सर्वाणि भूतानि समीक्ष्य ये मित्रस्य चक्षुषा समीक्ष्यमहे धृते द्रघुमः जयोक्ते सन्द्रजीव्याय सञ्जयोक्ते सन्द्रजीव्याय सम नमस्ते हरसे घोषोचिके नमस्ते अश्वर्चिके अन्यास्ते अशपतन्तु हेतयः पावको असंयुगो शिवो भवः
नमस्ते अस्तु विद्युते नमस्ते स्वायीनत्तवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रयान् आप अखदयः सन्तु दुर्मित्र्यास्ततस्मेयन्तु जोष्माद्वन्द्वे त्विष्वयन्भवयद्वीक्षं वा चक्षुर्वहितं पुरस्तात् चक्रतु चरत शयेम शरदः शतजीवेम शरदः शतघं शृणुयाम शरदः शतं बभ्राम शरदः शतं दीनाः श्याम शरदः शतं भूयाश्च शरदः शतातः शिवकाशे शिवकाशे काशि काशि शिव शिव त्राहि मां पार्वतीनाथ सर्वपापहरो हरः सर्वदुःखहरो भवः सर्वकष्टहरो भवः हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातः